नित्य सुने जाने वाले प्रातःकालीन मंत्र। कराग्रे वसते लक्ष्मी करमध्ये सरस्वती करमूले स्थितो ब्रह्मा प्रभाते करदर्शनम्। समुद्रवसने देवी पर्वतस्तनमण्डिते विष्णुपत्नी नमस्तुभ्यं पादस्पर्शं क्षमस्व मे। प्रातः स्मरामि गणनाथमनाथबन्धुं सिन्दूरपूरपरिशोभितगण्डयुग्मम् उदण्डविघ्नपरिखण्डनचण्डदण्ड माखण्डलादिसुरनायकवृन्दवन्द्यम्। प्रातः स्मरामि भवभीतिमहार्तिनाशं नारायणं गरुडवाहनमब्जनाभं ग्राहविभूतिवरवारणमुक्तिहेतुं चक्रायुधं तरुणवारिजपत्रनेत्रम्। प्रातः स्मरामि भवभीतिहरं सुरेशं गङ्गाधरं वृषभवाहनमम्बिकेशं खट्वाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरमौषधमद्वितीयम्। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हिमण्डलमृचोऽथ तनुर्यजुंसि सामानि यस्य किरणाप्रभवादिहेतुं ब्रह्माहरात्मकमलक्ष्यमचिन्त्यरूपं ब्रह्मा मुरारिस्त्रिपुरान्तकारी भानुशशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवा कुर्वन्तु सर्वे मम सुप्रभातम्। भृगुर्वसिष्ठः क्रतुरङ्गिराश्च मनुपुलस्यः पुलहश्च गौतमः रैभ्यो मरीचिश्च्यवनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः शनकः शनन्दनः सनातनोऽप्यासुरपिङ्गलौ च सप्तस्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवाः सप्तकुलाचलाश्च सप्तर्षयो द्वीपवनानि सप्त भूरादिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम्। पृथिवी सगन्धा सरसास्तथापः स्पर्शी च वायुर्ज्वलितं च तेजः नभः शब्दं महता सहैव कुर्वन्तु सर्वे मम सुप्रभातम्। इत्थं प्रभाते परमं पवित्रं पठे स्मरेद्वा शृणुयाश्च भक्त्या दुःस्वप्ननाशस्तु हि सुप्रभातम् भवेच्च नित्यं भगवत्प्रसादात्। पुण्यश्लोको नलो राजा पुण्यश्लोको जनार्दनः पुण्यश्लोका च वैदेही पुण्यश्लोको युधिष्ठिरः अश्वत्थामा बलिर्व्यासो हनुमांश्च विभीषणः कृपः परशुरामश्च सप्तैते चिरजीविनः। सप्तैतान् संस्मरे नित्यं मार्कण्डेयमथाष्टमं जीवेद्वर्षशतं साग्रमपमृत्युविवर्जितः। कर्कोटकस्य नागस्य दमयन्त्यानलस्य च ऋतुपर्णस्य राजर्षे कीर्तनं कलिनाशनम्। प्रह्लाद नारद पराशर पुण्डरीक व्यासाम्बरीश शुक शौनक भीष्मदाल्भ्यान्। रुक्माङ्गदार्जुन वसिष्ठ विभीषणादीन् पुण्यानिमान् परमभागवतान् नमामि। धर्मो विवर्धति युधिष्ठिरकीर्तनेन पापं प्रणश्यति वृकोदरकीर्तनेन शत्रुर्विनश्यति धनञ्जयकीर्तनेन माद्रीसुतौ कथयतां न भवन्ति रोगा। वाराणस्यां भैरवो देवः संसारभयनाशनः अनेकजन्मकृतं पापं स्मरणेन विनश्यति। वाराणस्यां पूर्वभागे व्यासो नारायणः स्वयं तस्य स्मरणमात्रेण अज्ञानी ज्ञानवान् भवेत्। वाराणस्यां पश्चिमे भागे भीमचण्डी महासती तस्या स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां दक्षिणे भागे कुक्कुटो नाम ब्राह्मणः तस्य स्मरणमात्रेण दुःस्वप्नः सुस्वप्नो भवेत्। उमा उषा च वैदेही रमा गङ्गेति पञ्चकं प्रातरेव पठेन्नित्यं सौभाग्यं वर्धते सदा। सोमनाथो वैद्यनाथो धन्वन्तरिरथाश्विनौ पञ्चैतान् यः स्मरेन्नित्यं व्याधिस्तस्य न जायते। कपिलः कालियोऽनन्तो वासुकिस्तक्षकस्तथा पञ्चैतान् स्मरतो नित्यं विषबाधा न जायते। हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं वै स्मरेन्नित्यं घोरसङ्कटनाशनम्। आदित्यश्च उपेन्द्रश्च चक्रपाणिर्महेश्वरः दण्डपाणिः प्रतापी स्यात् क्षुद्रबाधा न बाधते। वसुर्वरुणसोमौ च सरस्वती च सागरः पञ्चैतान् संस्मरेद्यस्तु तृषा तस्य न बाधते। सनत्कुमारदेवर्षि शुकभीष्मप्लवङ्गमाः पञ्चैतान् स्मरतो नित्यं कामस्तस्य न बाधते। रामलक्ष्मणौ सीता च सुग्रीवो हनुमान् कपिः पञ्चैतान् स्मरतो नित्यं महाबाधा प्रमुच्यते। विश्वेशं माधवं ढुण्ढिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानीं मणिकर्णिकाम्। महर्षिर्भगवान् व्यासः कृत्वेमां संहितां पुरा श्लोकैश्चतुर्भिर्धर्मात्मा पुत्रमध्यापयक्षुकम्। मातापितृसहस्राणि पुत्रदारशतानि च संसारेष्वनुभूतानि यान्ति यास्यन्ति चापरे। हर्षस्थानसहस्राणि भयस्थानशतानि च दिवसे दिवसे मूढ मा विशन्ति च पिण्डतम्। ऊर्ध्वबाहुर्विरोम्येष न च कश्चिच्छृणोति मे धर्मादर्थश्च कामश्च सा किमर्थं न सेव्यते। न जातु कामान्न भयान्न लोभात् धर्मं त्यजे जीवितस्यापि हेतोः। धर्मो नित्यः सुखदुःखे त्वनित्ये जीवो नित्यो हेतुरस्य त्वनित्यः। इमां भारतसावित्रीं प्रातरुत्थाय यः पठेत् स भारतफलं प्राप्य परं ब्रह्मादिगच्छति। सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकाल मोङ्कारममलेश्वरं केदारं हिमवत्पृष्ठे डाकिन्यां भीमशङ्करं वाराणस्यां च विश्वेशं त्र्यम्बकं गौतमीतटे वैद्यनाथं चिताभूमौ नागेशं दारुकावने सेतुबन्धेतनामेशं कुसुमेशं च शिवालये। द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तः सर्वसिद्धिफलो लभेत्। ॐ शान्तिः शान्तिः शान्तिः।